सिद्धिमिद्धिं ददातु मे। क्षुद्विपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वान् निर्णुत मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां ताभिहोपवे श्रियाम्। मनसः काममाकोटिं वाचः सत्यमसेमहे। पशूनां रूपमन्नस्य श्रीशयतां कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनी। आपस्सृजन्तु स्निग्धानि। चिक्लीतव समे गृहे मिच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यत्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्जां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमर्वकामिनीं। यस्यां हिरण्यं प्रभूतं गावो नास्योष्मा विन्देयं पुरुषाणः। यः शुचिः प्रयतो भूत्वा द्वह्यादाजमन्वः सूर्यां पञ्चदशषडं च श्रीरामस्रतं जपे। पद्मानने पद्म ओरो पद्माक्षे पद्मसम्भवे तन्मे भजसि पद्माक्षे तेन सौख्यं लभाम्यहम्। अश्वदाय गोदाय धनदाय महाधने धनं मे जोषतां देवि सर्वकामांश देहि मे। पुत्रपात्रधनं धान्यं हस्त्यस्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं यो धनं वसुः धनमग्निर्बृहस्पतिर्वरुणं धनमश्विन वैनतेय सोमं पिबतु वृत्रः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। ज्योतिर्जोगरामाज्यस्य बृहस्पतिर्जगदा मे मान्तानो त्वरिष्ठान् समे दधातु विश्वे देव स एह मादय तमो।